कमलवनमालाधवरुचिं भजन्ते ये सन्तः कलिजगरुणामे भगवतीं विरञ्ची प्रेयस्य तरुणधर शृङ्गारलहरी कवीराविर्भावि विदधति सदां रञ्जनमणि सवित्रीं वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्वां सहजननि सञ्चिन्तयति यः सकर्ता काम्यानां भवति महतां भङ्गिरुचिभिः वचोभिः वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवां सर्वामूर्ते अरुणमणिमम्यां स्मरति यः भवन्तस्य तस्य वनहरिणचारीणनयना सहोदस्यावश्य कटिकटिनगीर्वाणगणिका मुखं बिन्दुं कृत्वा उदयगमदस्तस्य ददतो हरातं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्य संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमभ्यासु रमयति रवीन्द्रस्तनयुगां किरन्तीमङ्गेभ्यः किरणनिकुरम्भामृतरसं हृदित्वा मादत्ते हिमकरशिलामूर्तिविमया ससर्वाणां तत्त्वं शमयति शकुन्तादिमैव वरपृष्ठां दृष्ट्या सुखयति सुधाधारशिरया कटिल्लेखातन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामा युगलिकबलानां तव कलां महापद्माटव्यां हृदिकमलमालेन मनसा महन्तः पश्यन्तो ददति परमाह्लादलहरी भवानि त्वं दासे मयि वितर दृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानि त्वं तस्मै दिशति मितसायुज्यम्।